श्रीमन्नारायणीयं दशकं 21 मध्योद्भवे भुव इलावृत नाम्नि वर्षे गौरी प्रधानवनिता जनमात्रबाजी शर्वेण मन्त्रनुतिभिः समुपास्यमानं संकर्षणात्मकमदीश्वर संश्रये त्वाम्। ॐ नमो नारायणाय। भद्राश्व नामक इलावृत पूर्ववर्षे भद्रश्रवोभिः ऋषिभिः परिणूयमानं कल्पान्तगूढ निगमोद्धरण प्रवीणं ध्यायामि देव हयशीर्ष तनुं भवन्तम्। ॐ नमो नारायणाय। ध्यायामि दक्षिणगते हरिवर्षवर्षे प्रह्लाद मुख्यपुरुषैः परिवेश्यमानम् उत्तुङ्गशान्त धवला कृतिमेकशुद्ध ज्ञानप्रदं नरहरिं भगवन् भवन्तम्। ॐ नमो नारायणाय। वर्षे प्रदीची ललितात्मनि केतुमाले लीला विशेष ललित स्मित शोभनांगं लक्ष्म्या प्रजापति सुतैश्च निषेव्यमानं तस्या प्रियाय धृतकाम तनुं भजे त्वाम्। ॐ नमो नारायणाय। रम्येऽप्युदीची खलु रम्यक नाम्नि वर्षे तद्वर्षनाथमनुवर्य सपर्यमानं भक्तैकवत्सलममत्सर हृत्सुभान्तं मत्स्याकृतिं भुवननाथ भजे भवन्तम्। ॐ नमो नारायणाय। वर्षे हिरण्मय समाह्वयमौतराहम् आसीनमद्रिधृतिकर्मटकामटाङ्गं संसेवते पितृगण प्रवरोर्यमायं तं त्वां भजामि भगवन् परचिन्मयात्मन्। ॐ नमो नारायणाय। किञ्चोत्तरेषु कुरुषु प्रियया धरण्या संसेवितो महित मन्त्रनुतिप्रभेदैः दंष्ट्राग्रगृष्टगणभृष्टगरिष्ठवर्ष्मा त्वं पाहि विज्ञनुत यज्ञवराहमूर्ते। ॐ नमो नारायणाय। यां यां दिशं भजति किं पुरुषाख्यवर्षे संसेवितो हनुमता दृढभक्तिभाजा सीताभिराम परमाद्भुत रूपशाली रामात्मक परिलसन् परिपाहि विष्णो। ॐ नमो नारायणाय। श्रीनारदेन सह भारतखण्डमुख्यैः त्वं साङ्ख्ययोगनुदिभिः समुभास्यमानः आकल्पकालमिह साधु जनाभिरक्षी नारायणो नरसकः परिपाहि भूमन्। ॐ नमो नारायणाय। प्लक्षेर्करूपमयि शाल्मल इन्दुरूपं द्वीपे भजन्ति कुशनामनिवह्निरूपं क्रौञ्चेम्बुरूपमत वायुमयञ्च शाखे त्वां ब्रह्मरूपमयि पुष्कर नाम्नि लोकाः। ॐ नमो नारायणाय। सर्वैर्ध्रुवादिपिरुडुप्रकरैर्गृहैश्च पुश्चादिकेष्ववयवेष्वभिकल्प्यमानैः त्वं शिंशुमार वपुषा महतामुपास्य सन्ध्यासुरुन्धि नरकं मम सिन्धुसायिन्। ॐ नमो नारायणाय। पातालमूलभुविशेषतनुं भवन्तं लोलैककुण्डलविराजि सहस्रशीर्षं नीलाम्बरं धृतहलं
భుజగాంగనాభిः జుష్టం భజే హరగదాన్ గురుగేహనాథ. ఓం నమో నారాయణాయ. శ్రీ హరయే నమః. శ్రీ పొన్ను గురువాయూరప్పనే శరణం. శ్రీ చోటానిక్కரை భగవతి అమ్మయే శరణం. ఆనంద చిన్మయనే శరణం. నారాయణ అఖిల గురో భగవన్ నమస్తే. సర్వత్ర గోవింద నామ సంకీర్తనం. గోవింద గోవింద.